Chapter 9, Sloka 15. ज्ञानयज्ञेन चाप्यन्ये ज्ञानयज्ञेन चाप्यन्ये ज्ञानयज्ञेन चाप्यन्ये यजन्तो माम् उपासते यजन्तो माम् उपासते यजन्तो माम् उपासते ज्ञानयज्ञेन चाप्यन्ये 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 यजन्तो माम् उपासते एकत्वेन पृथक्त्वेन एकत्वेन पृथक्त्वेन एकत्वेन पृथक्त्वेन बहुधा विश्वतोमुखम् बहुधा विश्वतोमुखम् बहुधा विश्वतोमुखम् एकत्वेन पृथक्त्वेन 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 बहुधा विश्वतोमुखम् ज्ञानयज्ञेन चाप्यन्ये यजन्तो माम् उपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतोमुखम्. Please like and share this video because you could be instrumental in helping someone around the world recite the Srimad Bhagavad Gita, thereby helping them to have a life of unending opulence, victory and prosperity. This is mentioned in chapter 18, sloka 78. Yes, don't forget to buy my book, Leadership Can Be Child's Play. Namaste.